लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गरामेश्वरीं दासीभूतसमस्तदेवमनितां लौकैकदीपाङ्गुरां श्रीमन्मन्दकटाक्षरब्दविभवब्रह्मेन्द्रगङ्गाधरां स्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मी च प्रसन्ना भव सर्वदा। ॐ प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां पादां पद्मालयां पद्मां शुचिं स्वाहां सुधां सुधां हिरण्यां हिरण्यं लक्ष्मीं नित्यपुष्टां विभावरीं अधिदें दीप्तां वसुधां वसुधारिणीं नमामि कमलां धां कामाक्षीं क्रोधसम्भवाम् अनुग्रहवदां बुद्धिमनघां हरिवल्लभाम् अशोकामनुदां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां पद्मामादरां पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मनन्दिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चन्द्रभुजां चन्द्ररूपां इन्दुशीतलाम् आह्लादजनीं पुष्टिं शिवां शिवकरीं सधीं विमलाविश्वजनीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियां भास्करीं बिल्वनिलयां वरारोहामि यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं जगदान्यकरीं सिद्धिं त्रैणसौम्यां शुभप्रदां नृपवेश्मकदानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुपक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गा महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्भन्नां भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गरामेश्वरीं दासीभूतसमस्तदेवमनिलां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षरब्दविभवब्रह्मेन्द्रगङ्गाधरां स्वां त्रैलोक्यकुटुम्बीं सरसिजां वन्दे मुकुन्दप्रियां नाथर्नमामि कमले कमलायदाश्री श्रीविष्णुसुत्कमलवासिनी विश्वनाथा क्षीरोदरे कमलकोमलगर्भगौरी लक्ष्मी प्रसीदते नमतां शरण्ये। ॐ अन्नपूर्णे सदापूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती। श्री मंगलांभायै नमः, श्री महालक्ष्मी नमः, ओम वरलक्ष्मी नमः। ओम performing Bhagavad Seva is not an easy thing. If one having full grace of Goddess Trishakti, Durga Lakshmi Saraswati, Rajarajeshwari, Logalogeshwari, Shanti Durga Parameshwari, then only one will able to perform such puja. These couples performed this puja on this auspicious day, Varalakshmi Vrata, Friday morning, Shrestha Nakshatra and Friday. When the Shrestha Nakshatra and Friday combined, that day is the birthday of Mahalakshmi. So, after performing Shanti Durga Puja, Sahasranama Archana, Trishadi Archana, Lalita Ashtottara Shada Archana, and after that the Lakshmi Puja, the Shanti Durga Puja completes. One who perform this Shanti Durga Parameshwari Puja, ending with the Lakshmi Puja, beget the entire source of materialistic as well as spiritual aspects
in this life. I wish all of you to beget such wonderful saukyas in your life. श्रीवर्चस्यमायुष्यमारोग्यमापिधाष्टोभमानं महीयते धान्यं धनं वशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः श्रीमहादेव्यै नमः शान्तिदुर्गा परमेश्वर्यै नमः श्रीमहालक्ष्म्यै नमः।